बहु श्रान्ता एव दृश्यते अम्ब किम अभवत् कानिचन कार्याणि आसन् अतः किञ्चित् श्रान्ता अस्मि किमर्थं सेवकाः कुत्र सन्ति तैः अवकाशः स्वीकृतः किमर्थम् अवकाशः तेषां ग्रामे उत्सवः प्रचलति तत्र भागं वोढुं ते गतवन्तः भगवत् कार्यं खलु सम्यक् एव अम्ब सेवकेषु तव बहु प्रीतिः परन्तु वयम् अधिकं स्वातन्त्र्यं दद्मः चेत् ते निर्भयाः भवेयुः तव आज्ञाः न पालयेयुः भोः वत्स अद्य आरभ्य त्वमेव अस्माकं व्यवसायप्रमुखः शुभाशयाः आशीषः च सर्वदा स्मर्यतां सौजन्यम् एव व्यापारस्य प्रतिष्ठानं दशवादने कार्यालयः प्राप्तव्यः खलु गच्छावः शीघ्रं नमस्सर्वेभ्यः श्रीमन् सुप्रभातम् सुप्रभातम् अद्य आरभ्य विक्रमः अस्माकं व्यवसायप्रमुखः सम्यक् श्रूयन्ताम् कार्यार्थं प्रतिदिनं समये आगन्तव्यं स्पष्टमिति मन्ये भोः विक्रम अहं गच्छामि कार्याणि अग्रे नीयन्ताम् शुभाशयाः वित्तविभागस्य प्रमुखः कः श्रीमन् गोविन्दमहोदयः तं प्रेषय श्रीमन् किन्तु सः तु अद्य अनुपस्थितः एवं तम् आहूय मम सन्देशं ददातु एकहोराभ्यन्तरे तस्य उपस्थितिः अत्र भवेत् इति आम् श्रीमन् शुभमध्याह्नः श्रीमन् ह्यः श्रुतं मया यत् भवान् अद्य आरभ्य नियोगस्य कार्यभारं वहति इति तथापि अद्य कार्यालये अनुपस्थितः कुतः अद्य अस्माभिः प्रस्तावाः प्रेषणीयाः जानासि खलु आम् श्रीमन् काचित् विपदागता एतादृशं दोषसमर्थनं सम्यक् नास्ति इतोपि क्षतिः भवति चेत् परिणामः अनुभोक्तव्यः श्रीमन् कृपया श्रूयतां मम जनकस्य न हि किमपि श्रोतुं सिद्धः अस्मि एतानि औद्योगिकपत्राणि परिशील्य अद्य एव प्रतिक्रियां समर्पय आम् श्रीमन् समर्पयामि विक्रमः कार्यालये कथं कार्यं कुर्वन् अस्ति सः उत्तरदायित्वं परिपूर्णतया पालयन् अस्ति स्वयं कार्याणि कर्तुं समर्थः अतः एव खलु प्रतिदिनं कार्यालयतः शीघ्रं गृहम् आगच्छामि साधु साधु आनन्दस्य विषयः अयं किन्तु मम एका चिन्ता गर्वितः सः कदाचित् ज्येष्ठेषु आदरं न प्रदर्शयति कर्मचारिणः प्रति सादरं व्यवहर इति मया बहुधा उक्तं सेवकैः सह तस्य व्यवहारः असभ्यः इति मया अपि दृष्टं कदाचित् तस्य वर्धने आवयोः पक्षतः एव दोषः जातः सः युवकः खलु पक्वता नास्ति तस्य किन्तु सः स्वस्य स्वभावं परिवर्तयेत् तदर्थम् आवां किं कुर्वः नमस्ते विशालः अस्मि अहं वैद्या सक्सेना सद्भाव चिकित्सालयतः किञ्चिदेव पूर्वं विक्रमः अत्र प्रवेशितः किम् अभवत् कारयानेन गृहं प्रत्यागमनसमये तस्य महान् अपघातः सञ्जातः हे भगवन् तस्मै ओ नेगेटिव् रक्तस्य आवश्यकता अस्ति यत् सद्यः अनुपलब्धम् अयं रक्तवर्गः विरलः अपि वैद्यवर्ये यत् किमपि यथा योग्यं करोतु कृपया अहं शीघ्रातिशीघ्रं तत्र प्राप्स्यामि पितः मम स्वागतसज्जीकरणार्थं धन्यवादः भोः विक्रम एतत् तव कृते न अहो एवं तर्हि कस्मै कोऽपि विशिष्टः अतिथिः आगच्छति वा सः निश्चयेन विशिष्टः किन्तु अतिथिः न सः पञ्चविंशतिवर्षेभ्यः अस्माकं कार्यालये निःस्वार्थतया कार्यं करोति गोविन्दमहाशय अस्मिन् अवसरे अहं भवतः आदरं कर्तुम् इच्छामि भवतः रक्तदानेन एव मम पुत्रः अद्य जीवति जनकस्य अनारोग्येण व्यस्तः अपि भवान् शीघ्रं चिकित्सालयम् आगत्य विक्रमस्य कृते रक्तं दत्तवान् तदर्थम् अहम् आजीवनं कृतज्ञः उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधुः सद्भिरुच्यते